Welcome to EPG पाठशाला. EPG पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च व्याहरामि. अहं प्रोफेसर किशोरचंद्र पाढ़ी. इदं प्रथमं पत्रं. विषयः लघुशब्देन्दुशेखरः. लघुशब्देन्दुशेखरग्रन्थस्य संज्ञाप्रकरणस्य सूत्रद्वयं समाश्रित्य व्याख्यानम् अधुना प्रचलति. प्रथमं सूत्रं भवति उपदेशे अजनुनासिकयित्. द्वितीयं सूत्रं भवति ऊकालो अज्रस्व दीर्घप्लुतः इति. अस्य पाठस्य मुख्यांशाः एवं भवन्ति. सूत्रार्थः प्रतिज्ञानुनासिक्याः पाणिनीयाः प्रत्याहारेषु इतां न ग्रहणम्. अनुनासिक इति निर्देशः असंगत इति शंका. तत्समाधानं च. निर्देशात् इत्यस्य तात्पर्यम्. ऊकालोऽज् सूत्रस्य अर्थः. ऊकारत्रयस्य क्रमेण प्रश्लेष निर्देशः. सूत्रे अच् ग्रहणस्य प्रयोजनम्. आदौ उपदेशे अजनुनासिक इति सूत्रस्य व्याख्या क्रियते. आदौ उपक्रमः. लाघवेन शास्त्रप्रवृत्त्यर्थं पाणिनिना संज्ञासूत्राणि प्रणीतानि. बह्व्युषु संज्ञासु इत्संज्ञा अन्यतमा भवति. इत्संज्ञा विधानाय पाणिनिना षट् सूत्राणि प्रणीतानि. तद् यथा उपदेशे अजनुनासिकयित् हलन्त्यम् अदेर्णी टुडवः शः प्रत्ययस्य चूटु लसक्वतद्धिते इति. इत्संज्ञा विधानाय वार्तिककारेण कात्यायनेन इर् इत्संज्ञावाच्या इति वार्तिकम् अपि पठितम्. एरूपसंख्यानम् इति वार्तिकमिदं चुटुसूत्रस्य भाष्ये प्राप्यते. परन्तु वार्तिकमिदं भगवता पतञ्जलिना प्रत्याख्यातम्. यतो हि अस्य वार्तिकस्य प्रयोजनं नास्ति इति पतञ्जलिना प्रतिपादितम्. अन्त्यस्य हलवर्णस्य इत्संज्ञा विधानाय हलन्त्यम् इति सूत्रम् उपन्यस्तं पाणिनिना. अच् वर्णस्य अनुनासिकस्य संज्ञा विधानाय उपदेशे अजनुनासिक इति सूत्रं पठितं तेन. अच् वर्णः अन्त्ये भवतु अनन्त्ये वा इति नास्ति विचारः. आदिवर्णस्य संज्ञा विधानाय अवशिष्टानि चत्वारि सूत्राणि उपपादितानि पाणिनिना. अधुना सूत्रस्य अर्थः उपस्थाप्यते. अत्र सूत्रे चत्वारि पदानि सन्ति. उपदेशे सप्तम्यन्तम् अचिति प्रथमान्तं पदम्. अनुनासिकः प्रथमान्तं पदम्. ईतपि प्रथमान्तं पदम्. अत्र सूत्रे कस्यापि पदस्य अनुवर्तनं न भवति. इदं संज्ञासूत्रम्. अतः का संज्ञा कस् संज्ञी इति विचार्यमाणे उपदेशे अनुनासिकः अचिति
संगी इति संज्ञा उपदेशे अनुनासिको वत्स इत्संज्ञा स्यातिति सूत्रार्थः प्रदर्शितः दीक्षितेन। अत्र सूत्रे अच् इति कुत्वाभावः आर्षः इति व्याख्याकारैः प्रतिपादितम्। तत्र प्रतिज्ञानुनासिक्याः पाणिनीयाः इति एका पंक्तिः अथवा एका फक्किका सिद्धान्तकौमुद्यां लिखितम् अस्ति। अस्य तात्पर्यम् उपस्थाप्यते। शास्त्रे अनुनासिकस्य उच्चारणचिह्नं नोपलभ्यते। अतः अनुनासिकज्ञानं कथं स्यात् इति जिज्ञासायां प्रतिज्ञानुनासिक्याः पाणिनीयाः इति दीक्षितेन उक्तम्। अर्थात अनुनासिकत्व ज्ञानं पाणिनी शिष्य परंपराया इदानीन्तनानां जायते इति अस्याः पंक्तेः आशयः। प्रतिज्ञायते स्वीक्रियते इति प्रतिज्ञा। प्रतिपूर्वकात् ज्ञान अवबोधने इति धातोः आतश्च उपसर्गे इति सूत्रेण कर्मणि अर्थे अङ् प्रत्यये स्त्रीत्व विवक्षायाम् अजाद्यतः टाप् इति सूत्रेण टप् प्रत्यये प्रतिज्ञा शब्दो निष्पन्नः। अनुनासिकस्य भावः आनुनासिक्यम्। अनुनासिक शब्दात् भावे अर्थे शय प्रत्यये अनुनासिक्य शब्दः सिद्धः। अनुनासिकस्य भावो व्यवहारो वा अनुनासिक्यम्। आनुनासिक्यं येषाम् इति विग्रहे बहुब्रीहि समासे प्रतिज्ञानुनासिक्याः इति पदं निष्पद्यते। पाणिनिना प्रोक्तम् अधीयते इति पाणिनीया, अर्थात पाणिनिना प्रोक्तम् पाणिनीयम् तत् अधीयते इति पाणिनीयाः, अर्थात व्याकरण अध्येतारः। प्रतिज्ञानुनासिक्यः इति पदं पाणिनीयाः इति पदस्य विशेषणं तथा च पाणिनीयाः प्रतिज्ञानुनासिक्याः भवन्ति इति तात्पर्यम्। तत्र प्रतिज्ञानं कथं भवति? प्रतिज्ञानं च अत्र अनुनासिक शब्देन कथनं व्यवहार रूपं वा। अनुनासिक शब्देन कथनस्य उदाहरणं यथा अदड डतरादिभ्यः पंचम्यः इति सूत्रे सिद्धं तो अनुनासिक उपधात् इति अनुनासिक शब्देन अद इति अकारस्य आनुनासिक्यम् उक्तं भाष्ये। अकारस्य इत्संज्ञालोपयोः पूर्वसवर्ण दीर्घो न भवति इति भाष्याशय। अत्र अदडादेशे अनुनासिक उपोधोत्वं क्रियते इत्यादिना भाष्यकारैः प्रतिपादितम्। प्रत्येकम् अयम् एव इति
कथनेन अनुनासिकत्व ज्ञानं सुलभम। द्वितीयं तु व्यवहारः, वर्णानां तत्वज्ञापकः व्यवहारः। तत्र आचार्याणां कार्यविशेषेण कृतः प्रयोगः। यथा सुप्रत्याहारे शु भवति, प्रथमा विभक्तौ एकवचने सुविभक्तेः प्रयोगः भवति। तत्र शु इत्यत्र यः उकारः सः उकारः अनुनासिकः। अतएव शोः उकारस्य अनुनासिकत्व अभावे पदान्ते रुत्व विसर्गौ न स्याताम्। यदि अत्र शु घटकस्य ऊकारस्य अनुनासिकत्वं स्वीक्रियेत तर्हि उपदेशे अच् अनुनासिकः इति नियमेन ऊकारस्य इस् संज्ञा स्यात्। एवं च शोः ऊकारस्य इस् संज्ञकत्वे रुत्व विसर्गौ न स्याताम्। अतएव शु घटकः उकारः न अनुनासिकः इति यदा विचारः प्रचलति तस्सिद्धान्तः शु इत्यत्र उकारः अनुनासिकः अननुनासिकः वा इति विचारे आचार्याणां व्यवहारः प्रयोगः एव प्रमाणम्। अतएव आचार्यस्य व्यवहारात् अनुमीयते शु इत्यत्र उकारः अनुनासिकः। अतः शोः ऊकारस्य अनुनासिकत्वात् पदान्ते स इत्यस्य रुत्वं जातं। तदनन्तरं रुत्वस्य विसर्गे रामः नरः इत्यादयः प्रयोगाः सिद्ध्यन्ते। अत्र पाणिनिपदं कात्यायन पतंजलि पदस्यापि उपलक्षणम्। अर्थात प्रतिज्ञानुनासिक्याः पाणिनीयाः इत्यत्र यत् पाणिनिपदं प्रदत्तं तत्पदं कात्यायन पतंजलि पदस्यापि उपलक्ष्यते। प्रतिज्ञा च न यस्य कस्यापि गृहीता, किंतु पाणिनीय व्याकरण शास्त्र प्रवर्तक आचार्याणाम एव प्रतिज्ञा गृह्यते। तदनन्तरं प्रत्याहारेषु इतां न ग्रहणम् इति वाक्यस्य तात्पर्यम् उपस्थाप्यते। प्रत्याहारेषु इस् संज्ञकानां वर्णानां बोधो न भवति इत्यर्थः। अजादि प्रत्याहारेषु मध्यगवर्णानामिव अन्त्यवर्णानाम् इत्संज्ञकानां ग्रहणं कथं न भवति इति जिज्ञासा भवति। अस्यां जिज्ञासायां प्रत्याहारेषु इतां न ग्रहणम् इति समाहितं दीक्षितेन सिद्धान्तकौमुद्या। अनुनासिकः इत्यादि निर्देशात् इति दीक्षितेन
सिद्धांत कौमुद्यां प्रतिपादितम्। अण् प्रत्याहारे णकारः इत्संज्ञकः, अतः अण् प्रत्याहारे अ इ उ एतेषां त्रयाणां वर्णानाम् एव ग्रहणं भवति। णकारस्य प्रत्याहारे ग्रहणं न भवति। एवं च अच् प्रत्याहारे चत्वारः इत्संज्ञकाः वर्णाः सन्ति, यथा अयुण् इत्यत्र णकारः, रुलुक् इत्यत्र ककारः, योङ् इत्यत्र ओकारः, अयौच् इत्यत्र चकारः। एते चत्वारो वर्णाः अच् प्रत्याहारे न संगृहीताः भवन्ति। एतदर्थम् उक्तं प्रत्याहारेषु इतां न ग्रहणम्। किन्तु किं प्रमाणं? कथम् अस्माभिः उच्यते प्रत्याहारेषु इति वर्णानां ग्रहणं न भवति इति? तत्र उच्यते अनुनासिकः इत्यादि निर्देशात् इति सिद्धान्तकौमुद्यां लिखितमस्ति। अधुना अनुनासिकः इत्यादि निर्देशात् इति पंक्तेः आशयः विचार्यते। प्रत्याहारे इत्संज्ञकवर्णानां ग्रहणं न भवति इत्यत्र किं प्रमाणम् इति प्रश्ने अनुनासिक इत्यादि निर्देशात् इति समाहितं दीक्षितेन। मुख नासिका वचन अनुनासिक इति सूत्रे पठितम् अनुनासिकम् इति पदम् अत्रार्थे प्रमाणम्। यदि प्रत्याहारे इत्संज्ञकवर्णानां ग्रहणं स्यात् तदा अच् प्रत्याहारे रुलुक् सूत्रस्थस्य ककारस्यापि ग्रहणं स्यात्। तथा च ककारस्य अच्त्वात् अनुनासिक इत्यत्र सकारोत्तरवर्तिनः इकारस्य ककारे रूपे अच् परे यणादेशे अनुनास्यकः इति जाते लोपव्यर्वणि इति सूत्रेण यकारस्य लोपे अनुनास्कः इति स्यात्। किन्तु अत्र सूत्रे अनुनासिकः इति प्रयोगः कृतः, परन्तु पाणिनिना अनुनास्कः इति प्रयोगं विहाय अनुनासिकः इति प्रयोगः कृतः। तथा च सूत्रकृता पाणिनिना यणादेशो अत्र न कृतः। अतः अनुनासिक इति निर्देशात् इदं कल्प्यते यत् प्रत्याहारेषु इतां न ग्रहणम् इति। तथा च प्रत्याहारे इत्संज्ञकानां वर्णानां ग्रहणाभावात् यणानिर्देशः न कृतः सूत्रकृता इति अस्य आशयः। अतएव सिद्धान्तकौमुद्यां नहि अत्र ककारे परे अस्कार्यं दृश्यते इति लिखितम् अस्ति। अर्थात अनुनासिक इत्यत्र ककारे परे यणादेश रूपम् अस्कार्यं न दृश्यते इति अर्थः। इत्थम् अनुनासिक इति निर्देशात् इति उक्त्वा प्रत्याहारेषु इतां न ग्रहणम् इति सिद्धान्तितम्। अधुना पुनः शंका उदेति यत् अनुनासिकः इत्यादि निर्देशः असंगतः इति शंका उत्थाप्यते।
ककारस्य पूर्ववर्तिनः इकारस्य स्थाने सर्वत्र यणादेशे प्रत्ययस्थात् इति सूत्रेण ककारात् पूर्वस्य अकारस्य इत्वविधानं व्यर्थं स्यात्। सर्वत्र प्रत्ययस्थात् सूत्रेण अकारस्य इत्वे कृते ककारात् पूर्वस्य तस्य इत्वस्य यणादेशेन अपहारेण क्वचिदपि ईकारो न श्रूयते। अतः इत्वविधानस्य अनर्थक्यं प्रसज्येत। अतः अनुनासिकः इति निर्देशः प्रत्याहारेषु इतां न ग्रहणम् अत्रार्थे प्रमाणं भवितुं नार्हति इति शंका आयाति। इत्वविधान सामर्थ्येन यणादेश अभाव कल्पनया दोषः नास्ति। अत्र समाधानं क्रियते। वस्तुतः इत्वविधान सामर्थ्यस्यापि प्रत्याहारेषु अनुबंध ग्रहण ज्ञापन द्वारेण एव यण अभाव कल्पना औचित्यातिति नागेशेन समाहितम्। अस्मिन् पक्षे साक्षात् यण विधायक सूत्रस्य बाधकल्पना भवति। एतद् अपेक्षया अनुबंधानां प्रत्याहारे ग्रहण अभावद्वारा यणः अभावकल्पनं युक्तं स्यात्। तथा च साक्षात् सूत्रबाध अभावेन इत्वविधान सामर्थ्यात् प्रत्याहारे इतां ग्रहणस्य अभावज्ञापनं युक्तम्। अस्मिन् कल्पे अच्त्वभाव निबंधना यणः अभावकल्पनं युक्तम्। तथा च साक्षात् सूत्रबाध अभावेन इत्वविधान सामर्थ्यात् प्रत्याहारे इतां ग्रहणस्य अभावज्ञापनं युक्तम्। एवं च अस्तु अभाव निबंधना यणः अप्राप्तिः इति साक्षात् सूत्रस्य बाधो न भवति इति नागेशः समाधत्ते। सिद्धान्तकौमुद्यां निर्देशात् इति यत् उक्तं तस्य तात्पर्यं विविच्यते। यदि इत्वविधान सामर्थ्यात् यण कार्यं न भवति इति कल्प्यते तदा सिद्धान्तकौमुद्याम् इत्वविधान सामर्थ्यात् इति वक्तव्यम् आसीत्। एवं च निर्देशात् इति कथनं न युक्तम् इति शंका याति। वस्तुतः निर्देशस्य मूलभूतम् इत्वमेव। तस्य च इत्वस्य विधान सामर्थ्यात् अत्र निर्देशात् इत्यस्य तात्पर्यं न तु शाब्दिको अर्थः। प्रत्याहारेषु इताम् इति अनुपपन्नम् इति शंका उत्थाप्यते। प्रत्याहारे अनुबंधानां कथम अजग्रहणेषु न इति वार्तिके प्रत्याहार शब्दो वर्ण समम्नायस्य बोधकः। प्रत्याहार शब्देन चतुर्दश सूत्री रूपस्य वर्ण समम्नायस्य ग्रहणं भवति। तथा च प्रत्याहारेषु इतां न ग्रहणम् इत्यत्र प्रत्याहार शब्दः न अनादिबोधकः भवितुम् अर्हति। वर्ण समाम्नाये तु इत्संज्ञकानां ग्रहणं भवति। अतः
प्रत्याहारेषु इतां न ग्रहणम् इत्यत्र प्रत्याहार शब्देन न तादृश्यस्य ग्रहणम् इति शंका आगच्छति। अधुना समाधानं क्रियते। आदिरन्तेन सहेता सूत्रेण यस्य संज्ञा कृता तस्य प्रत्याहार शब्देन भाष्यवार्तिकादौ व्यवहारः कृतः। तदुक्तं दीक्षितेन सिद्धान्तकौमुद्याम् आदिरन्त्येन इत्यनेन सूत्रेण कृतः संज्ञाः प्रत्याहार शब्देन व्यवह्रियन्ते। प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः यत्र इति व्युत्पत्त्यनुसारेण आदिरन्तेन इति सूत्रेण बोधितायाम् अनादिसंज्ञायां प्रत्याहार शब्दस्य व्यवहारः इष्टः। प्रत्याहारार्थं वर्णसमाम्नायः। प्रत्याहार पदस्य ईदृशार्थकत्वे वर्णसमाम्नाये प्रत्याहार व्यवहारः कथमिति जिज्ञासायां तादर्थ्यात् तत्शब्दम् इति नागेशेन समाहितम्। अर्थात यो हि यस्य अर्थः योपि तत्शब्देन व्यवह्रियते। उदाहरणं यथा जलापेक्षणे वृष्टौ सत्यां कश्चिदाह देवः अन्नं वर्षतीति। वृष्ट्या अन्नाधिक्यं स्यातीति अन्नार्थत्वात् वृष्टेः तत्र आरोप्य अन्नपदस्य प्रयोगो दृश्यते। तथैव प्रत्याहारार्थो वर्णसमाम्नाय इति प्रत्याहार शब्द प्रयोगः युक्तः। इत्थम् उपदेशे अजनुनासिक इति सूत्रस्य व्याख्यानं संपन्नम्। अधुना पाठ्यांशः आलोच्यते। उपदेशे अजनुनासिक इति संज्ञा विधायकं सूत्रम् अनुनासिकत्व ज्ञानं पाणिनि शिष्य परंपरया जायते। प्रतिज्ञानुनासिक्यः पाणिनीयाः इति दीक्षितेन उक्तम्। प्रतिज्ञायते स्वीक्रियते इति व्युत्पत्त्या प्रतिपूर्वकात् ज्ञाधातोः अङ् प्रत्यये प्रतिज्ञापदं निष्पन्नम्। अनुनासिकस्य भावो व्यवहारो वा आनुनासिक्यम्। अत्र शेय प्रत्यय। प्रतिज्ञा आनुनासिक्यम् येषामिति विग्रहे बहुव्रीहि समास। प्रतिज्ञा आनुनासिक्यम् येषामिति विग्रहे बहुव्रीहि समासः। प्रतिज्ञानं च अत्र अनुनासिक शब्देन कथनं व्यवहार रूपं वा। प्रतिज्ञा च न यस्य कस्यापि अपितु पाणिनीय व्याकरण शास्त्र प्रवर्तक आचार्याणामेव। अनुनासिक इत्यादि निर्देशात् प्रत्याहारेषु इतां ग्रहणं न भवति। प्रत्ययस्थात् सूत्रे इत्व विधान सामर्थ्यात् अपि प्रत्याहारेषु इतां न ग्रहणम्। प्रत्याहारार्थं वर्णसमाम्नाय एवं च आदिरन्त्येन सूत्रेण कृताः संज्ञाः प्रत्याहार शब्देन व्यवह्रियन्ते। अधुना ऊकालो अज् ह्रस्व दीर्घः प्लुतः इति सूत्रस्य व्याख्यानं क्रियते। आदौ उपक्रमः। अकारात् आरभ्य औकारं यावत् सर्वेपि वर्णाः स्वराः उभवल्लेव। यथा सिद्धान्तकौमुद्यां
अचः स्वराः इति उक्त। व्यंजन अनपेक्षया उदात्तादि द्वारा स्वयं राजन्ते इति व्युत्पत्त्या अकारादयः एव विस्तृतः स्वराः भवन्ति। स्वर्यन्ते शब्द्यन्ते इति स्वराः श्रु शब्द उपात्तयोरिति धातु निष्पन्नो अयम्। तेन स्वराणां स्पष्ट उच्चारणत्वं सिद्ध्यति। स्वरवर्णाः अनेक प्रकाराः इति व्याकरणात् ज्ञायते। यथा अवर्णस्य ह्रस्वरूपम् अ इति, दीर्घरूपम् आ इति, प्लुतरूपं च आ इति। अकारस्य एव वर्णस्य इमे प्रभेदाः संध्वनिनाम्ना भाषाशास्त्रे व्यवहृताः। यथा अल्फोन इति ह्रस्वस्वर दीर्घस्वर प्लुतस्वराणाम् उच्चारणे कालस्य मात्रा यद् गुणाः भवन्ति यत् गुणः भवति वायुपरिमाणम् अपि तद्गुणम् एव भवति। यथा ह्रस्व उच्चारणे कालमात्रैकगुणा वायुपरिमाणम् अपि एकगुणम्। दीर्घस्वर उच्चारणे उभयम् अपि द्विगुणं, प्लुतस्वर उच्चारणे च त्रिगुणं भवति। उदात्तादयः इव एतेपि स्वरस्य वैकल्पिकधर्माः सन्ति। तेन प्रतिस्वरं ह्रस्व दीर्घ प्लुतेभ्यः एकतमम् एव तिष्ठति। अत्र दीर्घे ह्रस्वसत्ता, प्लुते च ह्रस्वदीर्घसत्ता स्यात् इति न चिन्तनीयः। यतोहि तत्र न केवलं कालमात्रम् आधिक्यम् अस्ति, परन्तु उच्चारण कृतौ अपि पार्थक्यं दृश्यते। अधुना अत्र एकः विचारः आगच्छति। कु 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 इति कुकुटोरवजथाक्रमः ह्रस्व दीर्घ प्लुतस्वराणाम् उदाहरणं संगच्छते। श्लोकेषु प्लुतस्वर विचारो नास्ति, केवलं दूरात् आह्वानादिषु प्लुतस्वरस्य प्रयोजनम् अस्ति। अतएव उच्यते एकमात्रो भवेद् ह्रस्व, द्विमात्रो दीर्घ उच्यते, त्रिमात्रस्तु प्लुतोज्ञेय व्यंजनं चार्थमात्रकम् इति। अधुना सूत्रार्थः विविच्यते। अत्र सूत्रे पदत्रयम् अस्ति। उकालः प्रथमान्तं पदम्, अचिति प्रथमान्तं पदम्, ह्रस्व दीर्घ प्लुतः इत्यपि प्रथमान्तं पदम्। ऊश्च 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 वः इतरेतर योग द्वंद्व समासः। ऊ शब्दस्य प्रथमा विभक्तौ बहुवचने वः इति रूपम्। वाङ्काल उकालः, वाङ् इति षष्ठी बहुवचने रूपम्। वाङ्कालः उकालः इति फलितार्थकथनम्। उकाल इव कालो यस्य इति उकालः। सप्तमी उपमान पूर्वपदस्य ब्रहुव्रीहि वाच्यो वा चोत्तरपदलोपः इति वार्तिकेन अत्र बहुव्रीहि समासः विधेयः।
एवं च द्वितीय काल शब्दस्य लोपे ऊकालः इति रूपम निष्पन्नम। ह्रस्वश्च दीर्घश्च प्लुतश्च इति विग्रहे समाहार द्वंद्व समासे ह्रस्व दीर्घ प्लुतः इति। अत्र प्रश्नः आगच्छति, यदि समाहार द्वंद्व समासः स्यात् तर्हि सनपुंसकम् इति नियमेन नपुंसकलिंगं स्यात्, परंतु ह्रस्व दीर्घ प्लुतः इति पुल्लिंग निर्देशः कथम्? अत्र सौत्रत्वात् पुंस्त्वाम् छन्दोवत् सूत्राणि भवन्ति। अथवा ह्रस्वश्च दीर्घश्च प्लुतश्च इति विग्रहे इतरेतर जोग द्वंद्वे ह्रस्व दीर्घ प्लुतः इति। अत्रापि प्रश्नः समागच्छति, इतरेतर जोग द्वंद्वे बहुवचनं स्यात्, कथं ह्रस्व दीर्घ प्लुतः इत्यत्र एकवचन निर्देशः? तर्हि सौत्रत्वात् एकवचनम्। तथा च बाङ्काल इव कालो यस्य सोवच् क्रमात् ह्रस्व दीर्घ प्लुत संज्ञः स्यात् इति सूत्रार्थः संपद्यते। ऊकाल इति विपरीत निर्देशस्य प्रासंगिकता आलोच्यते। अयोन् इति माहेश्वर सूत्रे लोके च अकारस्य प्राथम्येन व्यवहारो दृश्यते। अतः ऊकालो अचिति सूत्रस्य स्थाने आकालो अचिति सूत्रं करणीयं स्यात्। अत्र ऊकालेति विपरीत क्रमेण कथं निर्देशः कृतः पाणिनिना इति प्रश्नः समुदेति। उत्तरं नागेशेन प्रदत्तम्। कुक्कुटरुते ऊकारे एक द्विमात्रिमात्रत्व प्रसिद्धेः अकारादयो नोक्तः इति नागेशेन समाहितम्। अर्थात कुक्कुटानां रुते, रुते नाम शब्दे, कुक्कुटानां शब्दे एकार द्वे तिस्रः मात्राः क्रमेण अनुभूयन्ते। एतद् लोकेपि प्रसिद्धं दृश्यते। अतः सूत्रे लोक व्यवहारस्य प्रसिद्धस्य शब्दस्य आश्रयणं पाणिनिना कृतम्। एवं च वर्णसमाम्नायम् उपेक्ष्य ऊकालो इति उक्तम्। ऊ इत्यत्र ऊकारत्रयस्य क्रमेण प्रश्लेष निर्देशः इति टीकाकारैः उक्तम्। सिद्धान्तकौमुद्यां शेखरे अपि आलोच्यते। अधुना ऊकारत्रयस्य क्रमेण प्रश्लेष निर्देशः इति विषये विचारः उपस्थाप्यते। ऊकाल इत्यत्र पूर्वम् एकमात्रस्य, ततो द्विमात्रस्य, ततः त्रिमात्रस्य इति क्रमेण प्रश्लेषेण निर्देशः कृतः, न भिन्नक्रमेण। अत्र विषये किं प्रमाणं? व्याख्यानमेव प्रमाणम् इति नागेशेन उक्तम्। यदि आदौ प्लुतस्य उकारस्य प्रश्लेषः स्यात् तदा तस्य ह्रस्वसंज्ञा स्यात्, यतः क्रमेण आदौ ह्रस्वसंज्ञा विधीयते। तथा च विभाषा पृष्ठवचने हेः इति सूत्रेण हेः प्लुतविधानेपि
उ इत्यस्य ह्रस्व संज्ञा विधानेन ह्रस्वः इकारः निष्पन्नः। अतः प्लुत विधानं व्यर्थं स्यात्। एवं च ह्रस्व उकारात् प्राक् दीर्घस्य उकारस्य पाठे अतो दीर्घ व्यञ् इति सूत्रं व्यर्थं स्यात्। अस्मिन् प्रश्लेषक्रमे ह्रस्वस्य उकारस्य दीर्घसंज्ञा स्यात्। अत्र दीर्घपदेन ह्रस्वस्य एव विधाने तादृशः अकारः भवामि इत्यादौ दीर्घात् पूर्वम् अपि अस्ति। अतः दीर्घविधानं निष्फलम्। दीर्घस्य उकारस्य न पूर्वं प्रश्लेषः इति एवं प्रकारेण व्याख्यानं कर्तव्यम्। वस्तुतः अत्र सूत्रे उकारत्रयस्य प्रश्लेषेण निर्देशे व्याख्यानं प्रमाणम् इति शेखरे प्रतिपादितम्। व्याख्यानं च ह्रस्व दीर्घ प्लुत संज्ञा त्रय विधान रूपम्। यदि प्रश्लेषः न करिष्यते तर्हि एकस्य एव उकारस्य संज्ञा त्रय विधाने गौरवं स्यात्, अयुक्तम् अपि स्यात्। यतः एकस्य स्थाने अनेक संज्ञाकरणं प्रत्याख्यातं भाष्ये गौरवत्वात्। क्रमेण प्रश्लेष निर्देशे प्रमाणम् उपस्थाप्यते। उकारत्रयाणां द्वन्द्व समासे जाते एकमात्रिकस्य उकारस्य प्रथमं प्रयोगे तस्य घी संज्ञकत्वात् द्वन्द्वे घी इति सूत्रेण पूर्वनिपातः उपपद्यते। यदि ततः परं प्लुतस्य निर्देशः क्रियेत तदा प्लुत प्रगृह्यावचि नित्यम् इति सूत्रेण प्रकृतिभावः प्रसज्येत। यतः उ इत्यत्र उ इति अचि परस्मिन् वर्तते। अतः क्रमेण प्रश्लेषः कृतः। तथा च सिद्धान्तकौमुद्याम् उक्तम् ऊश्च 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 वः इति। ऊपदेन स्व उच्चारण काल सदृशे लक्षण इत्यस्मिन् विषये आलोच्यते। अत्र ऊपदेन स्वोच्चारण काल सदृशो लक्षणया बोध्यते। अर्थात उ शब्दः उकार उच्चारण काल सदृशे लाक्षणिक। द्विमात्रा विशिष्टः उ शब्दः उकारोच्चारण काल सदृशो लाक्षणिक। एवं च त्रिमात्र विशिष्टः उ शब्दः उकारोच्चारण काल सदृशे लाक्षणिक। स कालो यस्य इति बहुव्रीहि समासः स्वीकृतः नागेशेन। अत्र श इति जातौ एकवचनम्। अतः बाङ्काल इव कालो यस्य शोवच् क्रमात् ह्रस्व दीर्घ प्लुत संज्ञः स्यात् इति अर्थः प्रतिपादितः दीक्षितेन। अभेदेपि सादृश्य विधानं भवति इति विचारः उपस्थाप्यते। स्वेन स्वस्य एव सादृश्यं न संभवति। अतः उकारोच्चारण काल सदृशस्य उकार उच्चारण काल सदृशः कालः नास्ति इति शंका जायते। वस्तुतः इदमेव समाधानं भवति। सादृश्यं न भेद घटितम् इति भाष्य सम्मतम्। अर्थात सादृश्यं भेदे एव न भवति
अपितु अभिन्नत्वेपि भवति। तेन अत्रापि अभेदे सादृश्य व्यवहारः उपपद्यते। अतएव राम रावणयोः युद्धं राम रावणयोरिव इति प्रयोगः प्रचलति। दीर्घप्लुतयोः अपि ह्रस्वसंज्ञा प्राप्नोति इति शंका उत्थाप्यते। उकारोच्चारणकालसदृशकालः इति प्रथमवाक्यघटकस्य उकारस्य अण्त्वात् अणुदीत् सवर्णस्य चा प्रत्यय इति सूत्रेण उकारः सवर्णस्य बोधकः भवति। तेन उशब्देन दीर्घप्लुतयोरपि ग्रहणं स्यात्। अतः उकार ऊकारयोः दीर्घप्लुतयोः ह्रस्वसंज्ञा प्राप्नोति। यदि द्विमात्रविशिष्टस्य अचः ह्रस्वसंज्ञा स्यात् तदा दा ल्यप् लू ल्यप् इत्यत्र ह्रस्वस्य पिति कृति तुक् इति सूत्रेण ह्रस्वत्व निबन्धनः तुक् स्यात्। एवं च प्रदाय प्रलूय इति रूपं न सिद्ध्यति इति दोषः आगच्छति। द्वितीय वाक्यादौ तु दीर्घ उकारस्य प्लुतस्य उकारस्य च अणुत्वाभावात् वर्ण समाम्नाये पाठाभावेन अणुदित सूत्रं न प्रवर्तते। अतः सवर्ण ग्रहणं न प्रसज्यते। अत्र समाधानं क्रियते। ऊ शब्दे अच्त्वं नियतमेव। अतः प्राकृते ऊ रूपो जह अच् इति एवं अन्वये अचः विशेषणतया उपादानं व्यर्थम्। अतः सूत्रे अजग्रहण सामर्थ्यात् उपदस्य उ सदृशे लक्षणा कल्प्यते। उ सदृशस्य अचः इव अजभिन्नस्य व्यञ्जनद्वयस्य संभवेन अजभिन्न व्यावृत्त्यर्थम् अजविशेषणम् आवश्यकम्। अतः अचः आवश्यकत्वेपि कालग्रहणं व्यर्थम्। यतः सादृश्यस्य कालकृतस्य ग्रहणात् स्वसदृश कालो अच् इति अर्थे लब्धे सूत्रे कालग्रहणं व्यर्थम्। कालपद उपादानेपि अणुदित सूत्रेण ऊकारस्य सवर्णग्राहकतया ह्रस्व दीर्घ प्लुतानां त्रयाणां ग्रहणं भवति। कालग्रहणे अकृतेपि तेषाम् असामान्य उपादानेन ग्रहणम् इति विशेषभावात् कालग्रहणं व्यर्थमेव। अतः उच्चारित वर्ण संबंधी काल सदृश एव कालो गृह्यते। उच्चारितेन ऊकारेण गृहीतस्य ऊकाल संबंधी कालस्य सदृश कालः न कल्प्यते। एतत् तात्पर्यम् आदाय एव यावत् तपरकरणं तावत् कालग्रहणम् इति भाष्ये उक्तम्। अर्थात् तपर सूत्र प्रवृत्ति द्वारा तपरकरणस्य यावत् फलं भवति तावत् फलं कालग्रहणस्यापि इति सिद्धान्तितम्। ततः पुनरपि तितौ छत्रम् इत्यत्र तुगापत्तेरिति शंका उत्थाप्यते। वर्णग्रहणे जातिग्रहणम् इति परिभाषा स्वीकृता। तथा च तितौ छत्रम् इति एतद् घटके अकारे उकारे च प्रत्येकम् एकैकमात्रा वर्तते। एवं च अ इति समुदाये अनायासेन द्विमात्रा भवति। तथा च वर्णग्रहणे जातिग्रहणम् इति परिभाषया अ उ इति समुदाये अस्त्व जातेः अतिदेशात् अस्त्वं सुरक्षितम् अस्ति।
तेन वर्णद्वयात्मकस्य दीर्घसंज्ञायां दीर्घात् पदान्तात् वा इत्यनेन सूत्रेण दीर्घात् पदान्तात् परस्य छत्र घटकस्य छकारस्य तुक् स्यात् इति शंका उदेति। अधुना समाधानं क्रियते। वस्तुतः निपातैकाजनां सूत्रे एकग्रहणं व्यर्थीभूय वर्णग्रहणे जातिग्रहणम् इति परिभाषा ज्ञापिता भाष्ये। अतः इयं ज्ञापकसिद्धा परिभाषा। अतः ज्ञापकसिद्धं न सर्वत्र इति परिभाषया वर्णग्रहणे जातिग्रहणम् इति परिभाषा न सर्वत्रिकी। तथा च अस्याः परिभाषायाः प्रवृत्तौ औ इति वर्णद्वयात्मक समुदाये अस्त्वाभावात् दीर्घसंज्ञा न प्राप्नोति एवं च तुकापत्ति शंकापि नास्त्येव। द्वितीय समाधानमपि नागेशेन प्रदत्तं यत् अंतरंगत्वेन ह्रस्वत्व निमित्त नित्य तुकः एव प्राप्तेश्च इति। अर्थात तितौ घटकम् औ इति एतत् निमित्तमाश्रित्य पदान्ताद् वा इति सूत्रं प्रवर्तते। एवं च केवलम् ऊकारमात्रम् आश्रित्य छेच इति सूत्रं प्रवर्तते। एवं च तदन्तर्भूत निमित्तकत्वात् छेच इति सूत्रम् अंतरंगम् पदान्तात् वा इति सूत्रं बहिरंगम्। अतः अंतरंगत्वात् छेच इति सूत्रेण नित्यतुकः एव प्रवृत्ति भवति इति नागेशस्य आशयः। अत्र सूत्रे अच ग्रहणस्य फलं विवेच्यते। सूत्रे अच ग्रहणस्य प्रयोजनं भवति प्रत्यक्ष इति रूपसिद्धि। अत्र तुकागमस्य व्यावृत्तिः अच ग्रहणस्य फलम्। क श अनयोः संयोगेन क्ष इति भवति। अतः व्यञ्जनद्वयस्य उच्चारणेन क्ष इति संयुक्ताक्षरस्य मात्राकालिकत्वं संजातं। तेन ह्रस्वसंज्ञायां ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तुक् प्राप्नोति। सूत्रे अच ग्रहणे कृते क्ष इत्यस्मात् अच्त्वाभावात् ह्रस्वसंज्ञा न भवति। एवं च तुकागम प्राप्ते शंकापि नास्ति। इत्थम् ऊकालो अज ह्रस्व दीर्घ प्लुतः इति सूत्रस्य व्याख्यानं समाप्तम्। अधुना पाठ्यस्य सारः उपस्थाप्यते। ऊकालो अज ह्रस्व दीर्घ प्लुतः इति संज्ञाविधायकं सूत्रम्। अनेन सूत्रेण तिस्रः संज्ञाः विधीयन्ते। ह्रस्व संज्ञा, दीर्घ संज्ञा, प्लुत संज्ञा च। एकमात्रस्य अचः ह्रस्व संज्ञा, द्विमात्रस्य दीर्घ संज्ञा, त्रिमात्रस्य प्लुत संज्ञा भवति। ऊश्च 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 वः इतरेतरयोगो द्वन्द्वः ऊकारस्य प्रथमा विभक्तौ बहुवचने रूपम्। ऊकालः इवकालः यस्य इति ऊकालः अत्र बहुव्रीहि समासः। ह्रस्वश्च दीर्घश्च प्लुतश्च इति विग्रहे समाहार द्वन्द्वः शौत्रत्वात् तत्र नपुंसकलिङ्गः। ऊश्च इत्यत्र ऊकारमात्रस्य ऊ ऊ उ इति क्रमेण प्रश्लेष निर्देशः। कुक्कुटानां शब्दे एका द्वे तिस्रः मात्राः क्रमेण अनुभूयन्ते। उपदेन स्व उच्चारण काल सदृशो लक्षणया बोध्यते। सादृश्यं भेदेव न भवति अपितु अभिन्नत्वेपि भवति। वर्णग्रहणे जातिग्रहणम् इति परिभाषा न सार्वत्रिके। सूत्रे अजग्रहणस्य प्रयोजनं भवति प्रत्यक्ष इत्यत्र तुकः व्यावृत्तिः।